प्रश्नवाससं रक्तगन्धं रक्तपुष्पैः भक्तानुकिलं देवं जगत्कारणमर्चितम् आविर्भूतं च सृष्टौ प्रकृतये पुरुषान्तरम् एवं ध्यायते नित्यं स योगी योगिनो वरः नमो राधपते नमो गणपते नमो प्रमदपते नमस्ते नमोदराय गदन्ताय विघ्नविनाशिने शिवसुतामृतमूर्तये एतत्तदर्शीशं यो अधीते स ब्रह्मो भूयाय कल्पते स सर्वत्र विघ्नैर्वादते स सर्वत्र सुखमेदते सा पञ्चमहापापात् प्रमुच्यते सायं ध्यानो दिवसकृतं पापं नाशयति प्रातरो धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्चन अपापो भवति सर्वत्र धियानो अपविघ्नो भवति धर्म अर्धं काममोक्षं च विन्दति इतदनुवाक्यं ब्रह्मध्यावरणं विद्यार्थिजगता चन्देति यो धूर्माङ्गलेनायति सविश्रमोपमो भवति यो लाजैर्याजति सैषवान् भवति समेधावान् भवति यो मोदकसहस्रेण यदि सवाञ्छितां फलमवाप्नोति या साजसमिद्भिरेति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणां सम्यग्राहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यं प्रतिमासनिष्ठसिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति या एवं वेद इत्युपनिषत् ओम शांति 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 तच्चयोरार्मीमहे गातुं यज्ञाय गातुं यज्ञमदे दैवी स्वस्तिरस्तनः स्वस्तिर्मानिषेभ्यः ऊर्ध्वं दिगादिदेशजं तन्नो अस्मद्विपदे शंचतुष्पदे ओम शांति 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 ओम श्रीमन्महागणाधिपते नमो नमः इति गणपतिरथपूजां च करिष्ये हरिः ओम् ओम भूर्भुवस्वाहा सर्वधर्मवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविन्दाय नमः।